मधुमानो वनस्पति मधुमाकुं मधुसूर्यः माधीरावो भुवनन्द्रः श्रीवामेश्वरनि मदना समयामि नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदहार्यः उतैनं विश्वाभूतानि सदृश्यो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीदुषे अदो ये अस्य सत्त्वानोऽहं देव्यो करन्नमः प्रमुञ्चदन्वनस्तुभयो रात्रियोज्यां यास्तदे अस्वैषवक्पराता भगवो वप अवदच्चदनुस्वकं सहस्राक्षसे सुदे निशीर्य शल्यानामुखा शिवो न सुमना भव विद्यं धनुःप्रवर्तिनो विसर्यो बाणवागुं मुत अले सन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मेदिष्टमहस्ते बभूव चेदनुः तयास्मान् विश्वदस्मयश्मया परिभुजा नमस्ते अश्वायुधाय अनाथताय दृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तपदन्वने परितेदन्वनो हेतिरस्मान् वरुणक्ति विश्वतः अदो यैषदिस्तवारे अस्मन्निदेहितम् मकाय विभ्रान्तकाय वाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय विद्युज्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नादिने नानापतये नमो नमो हरिकेशायोपवीतिने वृष्टानापतये नमो नमो भवस्ते जय जगदाम्पतये नमो नमो रुद्राय तथा विनेक्षेत्राणापतये नमो नमः सूताय हञ्चाय वनानापतये नमो नमः रोहिताय सपतये वृक्षाणापतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणापतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनापतये नमो नमः उच्चैर्घोषाय क्रन्दयते वत्तीनापतये नमो नमः कृत्स्नगीताय धावते सत्त्वनापतये नमः नमः सहमानाय निर्व्याधिनाव्याधिनीनापतये नमो नमः ककुवाय निषङ्गिने शेस्तेनापतये नमो नमो निषङ्गिनिषितिमते तस्कराणापतये नमो नमो वञ्जते परिवञ्जते स्थायूनापतये नमो नमो विचेरवे परिचरायारण्यानापतये नमो नमः सुखाविद्योजिघागुं सज्जो विष्णतापतये नमो नमो सिमध्यो नश्चञ्चलभ्यः प्रवृन्दानापतये नमो नमः स्नेशिने गिरिचराय पुरुषानापतये नमो नमः ऋषिमध्यो तन्वाभ्यस्य वो नमो नमः आतन्वानेभ्यः मृदधानेभ्यस्य वो नमो नमो आयच्छद्यो विसृतभ्यस्य वो नमो नमो सद्यो विद्यभ्यस्य वो नमो नमो आसीनेभ्यस्य यानेभ्यस्य वो नमो नमो सपद्यो जाग्रभ्यस्य वो नमो नमो तिष्ठद्यो धावभ्यस्य वो नमो नमो सभाभ्यस्य वो नमो नमो अस्येभ्यो अस्य पतिभ्यस्य वो नमः नमः आव्याधिभ्यो विविध्यन्तिभ्यस्य वो नमो नमः उपनाभ्यस्त्रगुं हतिभ्यस्य वो नमो नमो वृच्छेभ्यो वृत्सपतिभ्यस्य वो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्य वो नमो नमो गणेभ्यो गणपतिभ्यस्य वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्य वो नमो नमो महर्जः षण्णकेभ्यस्य वो नमो नमो रथेभ्यो रथपतिभ्यस्य वो नमो नमो सेनाभ्यस्तेनानिभ्यस्य वो नमो नमः शत्रुभ्यस्सङ्ग्रहेतृभ्यस्य वो नमो नमः रक्षाभ्यो रथकालेभ्यस्य वो नमो नमः कुलालेभ्यः कर्मालेभ्यस्य वो नमो नमः उन्दिष्टेभ्यो निशालेभ्यस्य वो नमो नमो ऋषिकृभ्यो धनप्रकृभ्यस्य वो नमो नमो ध्रुवयुभ्यस्वनिभ्यस्य वो नमो नमो सिद्ध्यस्य पतिभ्यस्य वो नमः नमो नीलग्रीवाय श्रीगन्धाय नमः कपर्दिने च युक्तकेशाय नमः संक्रांताय धन्वने च नमो गिरिशाय दिविविष्टाय नमो मीडिस्तमाय शेषमते च नमो ह्रस्वाय च वामनाय नमो बृहते च वर्गीयते च नमो वृद्धाय च समृद्धये च नमो अग्र्याय च प्रथमाय च नमः आसवे च अधिराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्जाय च साङ्गाय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुसेनाय च सुरथाय च नमः सूराय च विन्दते च नमो वर्मिणे च वरूधिने च नमो विल्मिने च कवचिने च नमः श्रुताय श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमुचाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च क्षतिमते च नमः तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय सुधन्वने च नमः श्रुत्याय च वद्याय च नमः काट्याय च नीत्याय च नमः श्रूत्याय सरस्याय च नमो नाट्याय च वैशम्भाय च
नमः कूप्याय च वार्याय नमो वर्षाय च वर्षाय नमो मेघ्याय च विद्युत्याय नमः ईद्रियाय च सत्याय नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय नमः साम्राय च अरुणाय नमः सिंहाय च पद्मते नमो उग्राय च भीमाय नमो अग्रेवदाय च दूरेवदाय नमो हन्त्रे च हरियसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय च इటు పడతల్లా नमो गुरुमानाय च विघ्नते च नमः अक्षिरते च ब्रह्मते च नमो वकीकेभ्यो देवानागुमृतेभ्यो नमो विष्णुकेभ्यो नमो विचिन्वकेभ्यो नमः आनिहतेभ्यो नमः आमीवत्येभ्येषां पुरुषाणां येषां वसूनां माघेर्मारोमो येषां किञ्चनामवतु या ते रुद्रशिवा तनो शिवा विश्वाहवेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमाकं रुद्राय तवसेकवत्रे शयद्वीराय प्रवरामहे मतिं यथा नश्यमसद्दिपदेश्वदेश्वं पृष्ठं ग्रामे अस्मिन् अनाथरम् मृडानरुद्रोतनोमये स्मृति शयद्वीराय सुनमस्मेते अस्तु रक्षाजनो ऐषदेव ब्रूह्यदासन शर्मधिपरदाः श्रीधृतङ्गतदं युवानं मृगन्नवेम उभद्रमुग्रम् मृडाचरित्रे रुद्रस्तवानो मन्यन्ते अस्मन्नेव पंसुताः सहस्राणि सहस्रदा बाहोस्तव हृदयः तास्या बीजानो पराधीनमुखाकृति सहस्राणि सहस्रदो ये रुद्रा हरिभुजां शेषां सहस्रयोजने वदन्त्वानि तन्मसि सर्वादा क्षमाचराः नीलग्रीवासिरिगन्धा दिवं रुद्रा उपसृताः ये वृक्षेषु यस्मिन् जला नीलग्रीवा विलोकिताः ये भूतानामधिपतयो विधिघातकवर्जिनः ये कन्येभ्यन्तस्य भूया कुन्दस्य दिशो रुद्रार्चस्ये तेषां सहस्रयोजने वदन्मानि धर्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्येभ्यो सर्पेभ्यो नमः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षे अमामृतात् ये ते सहस्रमणितं वाचा मृत्योर्मृत्यायन्तवे तान् विघ्नस्य सर्वान् अभयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसिरुद्रमाविशान्तकः तेनान्नेनायायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि मम वायुर्वक्षताम् ॐ शान्ति शान्ति शान्तिः हरि ओम अग्ना विष्णु सयोष सीमा वर्धन्तु वांगिरः जिम्नैव गिरागतं वाजश्चमे प्रसवश्चमे वैदिश्चमे गीतिश्चमे क्रतुश्चमे सरश्चमे श्रावश्चमे ज्योतिश्चमे सवश्चमे प्राणश्चमे वामः चमे व्यानश्चमे सुश्चमे चित्तञ्चम आदितञ्चमे वाक्चमे मनश्चमे गंगाजलम जिम्नैव जये विरागतं वाजश्चमे प्रसवश्चमे वैदिश्चमे गीतिश्चमे क्रतुश्चमे सरश्चमे श्रावश्चमे ज्योतिश्चमे सवश्चमे प्राणश्चमे वामः चमे व्यानश्चमे सुश्चमे चित्तञ्चम आदितञ्चमे वाक्चमे मनश्चमे चक्षुश्चमे दोषञ्चमे बलञ्चमे ओजश्चमे सहश्चमे आयुश्चमे जराचमे आत्माचमे धनोचमे सर्वचमे वर्मचमे अंगानिचमे स्थानिचमे वरूपंचमे शरीरानिचमे ज्येष्ठञ्चम आदिवच्चञ्चमे मञ्जुश्चमे वामश्चमे अमश्चमे अम्बश्चमे जेमाचमे वरिमाचमे प्रथमाचमे वर्षमाचमे दाभ्याचमे वृद्धञ्चमे वृद्धिश्चमे सत्यश्चमे श्रद्धाचमे दगश्चमे धनञ्चमे दिशिश्चमे क्रीडाचमे मोहश्चमे जातञ्चमे जनिष्यमानञ्चमे सुक्तञ्चमे सुकृतञ्चमे वित्तञ्चमे वेद्यञ्चमे भूतञ्चमे भविष्यञ्चमे सुगंचमे सुगंचमे बुद्धंचमे बुद्धिचमे संचमे मयश्चमे नकामश्चमे कामश्चमे सौमनसश्चमे भद्रञ्चमे यशश्चमे भगश्चमे द्रविणञ्चमे अंताचमे दत्पाचमे प्रेमचमे धृतिचमे संविच्चमे ज्ञातञ्चमे सुरुच्चमे रसूच्चमे धीरञ्चमे लयञ्चमे मृदञ्चमे विष्मञ्चमे नामयच्चमे जीवानुच्चमे दीर्घायुष्मञ्चमे नमित्रञ्चमे भयञ्चमे सुगंचमे दैनञ्चमे सुखाचमे सुदिनञ्चमे भूच्चमे सुन्दराचमे वयश्चमे रथश्चमे सत्विश्चमे सपीतिश्चमे कृष्णिश्चमे जयतिश्चमे औद्भुज्यञ्चमे रयिश्चमे रायश्चमे विष्णञ्चमे विष्णुञ्चमे विभुचमे बहुचमे भूयश्चमे पूर्णञ्चमे पूर्णकरञ्चमे शुच्चमे वीहेश्चमे वाष्टमे माठाश्चमे तिलाश्चमे मुद्गाश्चमे कल्पाश्चमे गोधूमाश्चमे वज्राश्चमे वियङ्गवच्चमे अनवश्चमे कर्मचमे सिद्धिश्चमे अग्निश्चमे दशमे सोमश्चमे दशमे सविताश्चमे दशमे सरस्वतीश्चमे दशमे भूषाश्चमे दशमे
ऋणिज्ञेन कल्पेतां गर्भाष्टमे वक्तात्मे त्रैविट्यमे त्रिविवाट्यमे वस्पञ्चमे अध्वञ्चमे आयुर्विघ्नन्तां प्राणविघ्नन्तां चक्षुर्विघ्नन्तां भोत्रविघ्नन्तां मनोविघ्नन्ताम् आत्मैकदस्मे त्रयोदस्मे पञ्चदस्मे सप्तदस्मे शुभश्च मोग्धाच यज्ञश्च भुवनश्च भुवनाधिपतिश्च त्रयोदस्मे पञ्चदस्मे सप्तदस्मे शुभश्च मोग्धाच यज्ञश्च भुवनश्च भुवनाधिपतिश्च ॐ सज्जो जातं प्रपद्यामि सज्जो जाताय वै नमो नमः भवे भवेनाति भवे भवसमां भगवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मणमनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्य सदा शिवो ॐ तच्चैयोरावृणीमहे गातुं जिज्ञाय गातुं जिज्ञवतये दैवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ओर्ध्वञ्जिकादिवेशजं तन्नो असुधिपते सञ्चितिष्पदे ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीर्षः वृषः सहस्राण्डसहस्रपात् सभूमिं विशतो ऋत्वा अत्यधिष्ठद्दशाङ्गुलं पुरुष ये वेदकं सर्वं यद्भूतं यच्च भव्यं तामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायास्य पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वावदि पुरुषः पादोऽस्येह भवात्मनः ततो विश्वं व्यक्रामतु शासनानसने अभि तस्माद्विरणजायत विराजो हरिपुरुषः सजातो अत्यरिचता पश्चात्मे मधोवरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीराज्यं ग्रीष्म येष्म शरद्रवि सप्तास्यासन् परिदयः श्रीसप्तसप्तकृताः देवा यज्ञं तन्वानाः अभद्रं पुरुषं वसं तैयज्ञं वरेण्योक्षन्तु पुरुषं जातमकृतः तेन देवा अयजन्ता साध्यार्षयस्ते तस्मात् सर्वभूतः संवृतं वृषदाज्यं वसुस्ताकृत्यक्रेवायोजान् आरण्यान् ग्राम्याश्रये तस्मात् सर्वभूतः ऋतस्सामानजिघ्नरे चन्दाग्ं जिघ्नरे तस्मात् यदि तस्मात् अजायत तस्मादस्वाजायन्त एकेषु वयाततः गावो जिघ्नरे तस्माज्जाता अयवयः यत्पुरुषं जदतु कतिधाम्य कल्पयन् मुखङ्गिमस्तकौ बाहु बाहुरुवासा उच्यते ब्राह्मणो अस्यापकमासीत् बाहुराजन्यकृतः भूरुसदस्य द्वयस्याः पद्याकं शूद्रो अजायत चन्द्रमा मासो जातः चक्षुर्सूर्यो अजायत मुखा इन्द्रश्चाग्नि च प्राणाद्वायुर्जायत नाभ्य आसीदन्तरिक्षं शीर्ष्णोदय संवर्तत पद्यां भूमिं कल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्कृपाले सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वा अभिवदनितास्ते धाता पुरस्ता जिमुता जहार शक्रप्रविद्वान् सहस्रः तमेवं विद्वान् अमृतयो भवति नान्यः पन्था अयनाय विजते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते कनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्पूर्णपृथिव्यैरसाख्य विश्वकर्मण संवर्ततादि तस्य स्वस्ता वीरद्रोहमेति तत्पुरुषस्य विश्वभाजानमग्रेः वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं नदवर्तात् तमेवं विद्वान् अमृतयो भवति नान्यः पन्था विधेनाय प्रजापतिश्चर्तिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरात् परिजानाति हरिं हरीचीनां परिविच्यन्ति वेदसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः न भोरिचाय ब्राह्मये विजं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्मैवं ब्राह्मणो विज्ञात् अस्य देवाः संवसे ह्रीचते लक्ष्मी च वद्नौ अहोरात्रे वास्वे नक्षत्राणि रूपम् अस्मिन् जातम् इष्टं मनुष्याणाम् अमुं मनुष्याणां सर्वं मनुष्याणां ॐ दच्चैयोरावृणीमहे गातुं जिघ्नाय गातुं जिघ्नवतये दैवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः मूर्ध्वञ्जिगादिवेशजं
तन्नो सदेवदे ईशं चतुष्पदे ओम शांति शांति शांति। भवाय नमः सर्वाय नमः त्रिलोकेशाय नमः श्रीकंठाय नमः शिवप्रियाय नमः उग्राय नमः कपालिने नमः कामराय नमः अंधकासुरसूदनाय नमः गंगाधराय नमः ललाटाक्षाय नमः कालकालाय नमः कृपानिधये नमः भीमाय नमः परशुहस्ताय नमः मृगपाणिये नमः जटाधराय नमः कैलासवासिने नमः कवचिने नमः कठोराय नमः त्रिपुरांतकाय नमः वृषांकाय नमः वृषभरूढाय नमः भस्मोद्धूलितविग्रहाय नमः सामप्रियाय नमः सर्वाय नमः त्रैमूर्ति नमः अनीश्वराय नमः सोमसूर्याग्निलोचनाय नमः यज्ञाय नमः पंचवक्राय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः गणानाथाय नमः प्रजापतये नमः गिरीशाय नमः अनगाय नमः भुजंगभूषणे नमः गिरीशवाय नमः कृतवासने नमः पुरराते नमः भगवते नमः ब्रह्मदाधिपाय नमः मृत्युंजयाय नमः सूक्ष्मधनवे नमः जगद्वापिने नमः जगद्गुरुवे नमः योमकेशाय नमः महासेनजनकाय नमः चारुविक्रमाय नमः रुद्राय नमः भूतपतये नमः ऐहिर्बुद्ध्याय नमः दिगंबराय नमः अष्टमूर्तये नमः अनेकात्मे नमः शाश्वताय नमः खंडपरसवे नमः अजाय नमः पाशविमोचनाय नमः मृडाय नमः पशुपतये नमः देवाय नमः महादेवाय नमः पुष्पदन्तविदे नमः दक्षद्रव्यक्ताय नमः सहस्रक्षाय नमः सहस्रवदे नमः अपवर्गभ्रान्ताय नमः अनन्ताय नमः तारकाय नमः परमेश्वराय नमो नमः। गंगापार्वतीश्वर स्वामी अवसरार्थं निर्माणयामि योगदीपानन्तरं शुद्धाचमनीयं समर्पयामि। श्रीहस्तेश्वराणि भवन्तु जिन्स्वागरपर्यन्तं स्वामी विघ्नेश्वर स्वामी ब्रह्मण्येश्वर स्वामी आनन्दकपूर्णया जनं दर्शयामि।
శంకర శంభో శంకర విశ్వమేవేదం పురుషతద్విశ్వముపజీవతి పతిం విశ్వస్యాత్మే సర్గం శాశ్వతకం శివపండితం నారాయణం మహాజ్ఞేయం విశ్వాత్మానం పరాయణం నారాయణ పరో జ్యోతిరాత్మా నారాయణ పరః నారాయణ పరం బ్రహ్మ తత్వం నారాయణ పరః నారాయణ పరో ధ్యాతా ధ్యానం నారాయణ పరః యజ్జగీజగత్సర్వం దృశ్యతే యేసు విదేవి వా అంతర్బహిర్జ తత్సర్వం వ్యాప్య నారాయణ స్థితః అనంతమవ్యయం కవిగం సముద్రేంతం విశ్వశంభువం పద్మకోశప్రతీకాశకం హృదయం చ యదోమకం అధో వరిష్యాదితస్యాంతేనాధ్యాముపరితిష్టతి జ్వాలమాలాకులం భాతి విశ్వస్యాయతనం మహతు సంతతకం శిలావిష్కలం వచ్చాకోశసన్నిభం తస్యాంతే సుషిరకం సూక్ష్మం తస్మిన్ సర్వం ప్రతిష్ఠితం तस्य मध्ये महानग्ने विश्वाचर्विश्वतोमुखः स्वग्रभुग्यवजन्तिष्ठन्नाहारमजरकविः हिरगोजवदस्यायीरस्मयस्वसन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वन्यदिका अनियोद्वायवचितः नीलतो यदमध्यस्थान् विद्युल्लेखे भास्वर नीवारसुखवर्तन्वी पीताभाः स्वजनुपमा तस्यासिकाया मध्ये परमात्मा यवचितः सब्रह्मशिवरीतेन्द्रदोक्षरवर्मसराडु राजाधिराजाय व्रतय्य साहिनेः नमो वयं वैः श्रवणाय कुर्महे समे कामां कामकामाय मह्यं कामेश्वरो वैः श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सर्यं ॐ तत्सर्वं ॐ तत्पुरो नमः अंतश्चरति भूतेषु आयां विश्वमूर्तिषु तं यज्ञस्तमषट्कारस्तम् इन्द्रस्तं रुद्रस्तं विष्णुस्तं ब्रह्मत्वं प्रजापतिः त्वं तदा पापो ज्योतिरसंवृतं ब्रह्मभूर्भुवस्सुवरोम् अदैदं विष्णे जगु निरोपति यज्ञो वै विष्णुः यज्ञेनान् प्रतिष्ठति स्तोत्रयो भवति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठाय स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ओम सज्जोजातं प्रपद्यामि सज्जोजाताय वै नमो नमः भवे भवेनादिभवेव समां भगवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो परविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतगमनाय नमो मणन्मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानतरो विद्यानाम् ईश्वरतरो भूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्य सदा शिवों कल्लकद्गुणि ईश्वर स्वाम प्रसादं यजमानस्य साकुण्डानि अतैवानस्याभियोगतस्य सिद्धार्थ राजा वेङ्कटमार्कण्डेयो नामदेशः सहस्रमति